अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वम् मार्दवं ह्रीरचापलम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वम् मार्दवं ह्रीरचापलम् स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्ध्राच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्ध्राच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते। रामचन्द्राय जनकराजजा मनोहराय मामकाभीष्टदाय महितमङ्गलम् रामचन्द्राय जनकराजजा मनोहराय मामकाभीष्टदाय महितमङ्गलम् कस्तूरी तिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणम् सर्वांगे हरिचन्दनं च कलयं कंठे च मुक्तावलीं गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि विजयते गोपालचूडामणि कस्तूरी तिलकं
ललाटफलके वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकम् करतले वेणुम् करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् च कलयम् कण्ठे च मुक्तावलीम् गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि विजयते गोपालचूडामणि